प्रणामाः सर्वेभ्योऽपि स्वागतम्। अत्र उपस्थितौ स्तः प्रमोदवर्धनः अपि च सम्मोदवर्धनः। किञ्चिदुच्चैः प्रमोदवर्धनः अपि च सम्मोदवर्धनः कौण्डिन्यायिनौ नेपालदेशात् आगतौ। शिवराजाचार्यस्य पुत्रौ अत्र ज्योतिर्विषये भाषितुम् आगतवन्तौ। अस्माकं सौभाग्यात् एकं सन्दर्शनं चलच्चित्ररूपेण गृहीतुं यतामहे। आदौ कृपया भवतोः परिचयं सूक्ष्मरूपेण, यथा किं पठितं, केषु विषयेषु रुचिः इति सूचयतु। अहं बाल्यादेव संस्कृतभाषां श्रोतुं, वक्तुं, पठितुं च संलग्नः जातः। मम कुटुम्बे तादृशं पर्यावरणम् आसीत्, तेन कारणेन अहं संस्कृतस्य विविधेषु विषयेषु अध्ययने संलग्नः जातः। मम पितृचरणः षडङ्गसहितस्य वेदाध्ययनस्य कर्तव्यतां मत्वा तस्मिन् अध्ययने संलग्नः आसन्। तस्मात् कारणादपि मम कृते सुलभम् अभूत्, एतत् सर्वम् अध्ययनं सुलभम् अभूत्। तत्र उपनयनानन्तरं वेदस्य अध्ययनं प्रारब्धम्। अस्माकं मध्यन्दिन्यवाजसने शुक्लयजुर्वेदशाखा वर्तते, तस्याः शाखायाः संहिताग्रन्थः पूर्वम् अधीतः। पश्चात् कस्मिन् वयसि एतत् तदध्ययनम् उपनयनानन्तरम् एव दशमे वर्षे मम उपनयनं जातं। तदनन्तरं पश्चात् पुनः शतपथब्राह्मणस्य अध्ययनश्रौतसूत्रस्य, पारस्करगेयसूत्रस्य च अध्ययनं गुरुपरम्परागतरूपेण शास्त्रीयनियमानुसारम् अभूत्। तथा च मम रुचिः बाल्यादेव व्याकरणे, गणिते, ज्योतिषे च आसीत्। तेन कारणेन यदा मम पितृचरणः वेदाङ्गज्योतिषस्य अध्ययनं कृत्वा, सम्यक् अध्ययनं कृत्वा तस्य व्याख्यां कर्तुं संलग्नः आसन्, तदा मम अपि रुचिः प्रबद्धा, अहमपि तस्मिन् कार्ये किञ्चित् किञ्चित् संलग्नः जातः। तेन कारणेन अपि मम ज्योतिषे विशेषतया अध्ययनम् अनुसन्धानञ्च, तथा च वैदिकग्रन्थेभ्यः ज्योतिषविषयकप्रमाणानां सङ्कलनं, तस्य तुलनाकार्यम् अपि अहं तदानीमेव कर्तुं लग्नः। तथा च पश्चात् मया विविधासु भाषासु ज्योतिषसम्बद्धाः बहवः लेखाः, अनुसन्धानात्मकाः निबन्धाः रचितः, प्रकाशिताश्च। इत्थम् अहं तत्र औपचारिकरूपेण विश्वविद्यालयीय पद्धत्या मीमांसाशास्त्रं पठित्वा तस्मिन्नेव विषये आचार्यं विद्यावारिधिं च कृत्वा नेपालसंस्कृतविश्वविद्यालये इदानीं वाल्मीकिविद्यापीठे मीमांसाविषयम् अध्यापयन् अस्मि, तथा च ज्योतिषविषये अपि मम कार्यं प्रचलति। वेदाङ्गज्योतिष लघुधमुनिप्रोक्तवेदाङ्गज्योतिषानुसारं वैदिकतिथिपत्रं मया चतुर्दशवर्षपर्यन्तं प्रकाशितमपि अस्ति। इदानीमपि तस्य अन्यस्य वर्षस्य निर्मितिः सम्पन्ना वर्तते। साधु साधु। तर्हि कस्मिन् वयसि भवतः कल्पसूत्राध्ययनं निष्ठितं, समाप्तं? तत् किञ्चित् पश्चात् अभूत्। ऊनत्रिंशे वयसि एव मया तत्र कल्पसूत्रस्य ब्राह्मणादि प्रायेण विंशतिवर्षेभ्यः पूर्वमेव समाप्तं, पूर्वं संहिता।
एवञ्च सम्मोदाचार्यवर्य, भवतः शिक्षणं कथम् अवर्तत? द्विजचरणानां मध्ये एषा आसीत् यत् अधुना या पद्धतिः शिक्षापद्धतिरित्युच्यते सा वस्तुतः शिक्षापद्धतिः नैव. तेन समयस्य नाशो भवति, मतिः अपि भ्रष्टा भवति इति दृढः विचारः आसीत्. तेनैव कारणेन अहम् एकादशवर्षपर्यन्तं गृहे गृहे एव उषित्वा खेलनकूर्दनादिकं कृत्वा संस्कृतभाषायां लेखनं पठनं रूपावल्यादिघोषणं पितृचरणैः कृतं वेदभाषा निघण्टोः घोषणम् एतदेव कृत्वा मम पञ्चवर्षादारभ्य एकादशवर्षपर्यन्तं समयो गतः. ततः परं तत्र अस्माकं मध्यमवर्गीयत्वात् किञ्चित् औपचारिकशिक्षणमपि आवश्यकम् अथ इति मत्वा तत्र सर्वकारीये संस्कृतविद्यालये अहं षष्ठकक्षातः दशमकक्षापर्यन्तं पठितवान्. अत्र मम विषयः व्याकरणमासीत्. तत्र पुरातनसुखदेववर्यः आसन् मम गुरवः, व्याकरणस्य गुरवः आसन्. तत्र गृहे एव उपनयनादनन्तरं वेदाध्ययनमपि प्रारब्धं, परं तस्य शतपथाध्ययनं तु अस्माकं सहैव अभूत्. तत्र कल्पसूत्राणामपि अध्ययनं. मम विशेषतः रुचिः व्याकरणे जाता. ततः परं गणिते अपि मम रुचिः अस्त्येव. परं विशेषतः यदा यत् वेदाङ्गज्योतिषस्य व्याख्या पितृचरणैरारब्धा, तत्र सहैव मिलित्वा तेषां श्लोकानां विषये चर्चा परिचर्चा आरब्धा इति मम विशेषतः एतस्मिन् वेदाङ्गज्योतिषे अपि रुचिः अभवत्. अन्यथा तु मम विद्यालये विषयत्वेन व्याकरणविषयः आसीत्. साधु साधु. भवतापि शालां प्रारम्भतः न गता शाला? नैव, केवलं पूर्वमध्यमपरीक्षायां स्थातुम् अहं वाराणसीं गत्वा, काष्ठमण्डपनगरात् वाराणसीं गत्वा, तदा मम वयः 12 वर्षात्मकमेव आसीत्. तदा एव मया विद्यालयः दृष्टः. भवन्तः पञ्चभ्रातरः खलु? एवं सर्वेषामपि शिक्षणमेवम् आसीत् संस्कृत. एवं षट् कक्षातः पूर्वं तु केनापि आधुनिकविद्यालयो न गतः. अस्तु अस्तु अस्तु, धन्योऽस्मि. अधुना मुख्यविषयं प्रविशामहे. तत्र ज्योतिर्विषये भवत् पितृचरणैः यत् सिद्धान्तम् आविष्कृतं तद्विषये ज्ञातुमिच्छामः. तत्र मुख्यांशाः के इति कृपया भवान् वदतु. अत्र वेदस्य एव मुख्यत्वात् वेदानुसारमेव अस्माभिः धर्मकार्याणि कर्तव्यानि इत्यत्र प्रायः विदुषाम् ऐकमत्यं वर्तते. वेदस्य निर्देशनानां पालनं कर्तुं तत्र वेदाङ्गानि आवश्यकानि भवन्ति. वैदिकविधयः वेदाङ्गैः स्पष्टतया व्याख्यायन्ते, निर्दिश्यन्ते च. तेन कारणेन अस्माभिः शिक्षाकल्पव्याकरणनिरुक्तच्छन्दो रूपैः वेदाङ्गैः सहैव वेदाङ्गज्योतिषस्य अपि अध्ययनं कर्तव्यम्, अर्थः अपि ज्ञातव्यः, प्रयोगश्च कर्तव्यः इति बुद्ध्या मम पितृचरणैः वेदाङ्गज्योतिषस्य सिद्धान्तानाम् अन्वेषणं
कृतं तत्र एते सिद्धान्तः प्राप्तः यत् वर्षस्य आरम्भः उत्तरायणारम्भेण सह भवति न तु विषुवत्कालात् इति तथा च वैदिकपञ्चवर्षात्मकयुगस्य निरूपणं यस्मिन् शास्त्रे भवति तदेव वेदाङ्गज्योतिषशास्त्रं लगदमुनिप्रोक्ते ज्योतिषग्रन्थे च वैदिकपञ्चवर्षात्मकयुगानां विवरणं वर्तते तेन कारणेन एतदेव मुख्यं वेदाङ्गज्योतिषम् इति मन्तव्यं तथा च गुरुपरम्परया अपि लगदमुनिप्रोक्तं वेदाङ्गज्योतिषमेव ऋग्वेदिभिः अर्चज्योतिषरूपेण यजुर्वेदिभिश्च याजुषज्योतिषरूपेण गुरुपरम्परया पठ्यते तस्मात् कारण एतस्य सिद्धान्तः अस्माभिः ज्ञातव्यः प्रयुक्तव्याश्च इति मतिः अस्मत् पितृचरणानाम् अभूत् तस्मात् अत्र के सिद्धान्ताः सन्ति इति ते च प्रचलितपञ्चाङ्गगणनापद्धत्या सह सम्वदन्ति अथवा कियताप्यंशेन न सम्वदन्ति इत्यत्र अपि तत्र विचारः कृतः अन्यश्च सिद्धान्तः वर्तते उत्तरायणस्य अन्ते आषाढमासे वैदिके शुचौ मासे ये तथा च दक्षिणायनस्य अन्ते पौषे मासे वैदिके सहस्ये मासे एव अधिकमासः मन्तव्यः अन्येषु मासेषु अधिकमासः न मन्तव्यः तथा च अहोरात्रात् मघः तिथिः अत्र वेदेषु अपि अहोरात्राणामेव उल्लेखः लभ्यते मासेषु द्वौ पक्षौ भवतः पक्षेषु पञ्चदश अहोरात्रः भवन्ति इति उल्लेखः वेदेषु लभ्यते तेन कारणेन अहोरात्रात्मिका तिथिः एव स्वीकर्तव्या वैदिकैः इति तदनुसारेणैव तत्कारणेनैव पूर्णिमायाः राका अनुमतिः इति द्वैविध्यं तथा च अमावास्यायाः शनिवाली कुः इति द्वैविध्यं च वेदेषु एव लभ्यते तस्मात् कारणात् अस्माभिः अहोरात्रात्मिका तिथिः स्वीकर्तव्या तथा च यस्मिन् मासे ऊनत्रिंशत् अहोरात्रः भवन्ति तदा कृष्णपक्षस्य चतुर्दश्यः क्षयो मन्तव्यः इति एतादृशः सिद्धान्तः अत्र वर्तन्ते अप्रोप्रियंशो वर्तते वा तत्र अधिकमासगणनाम् अपि च अहोरात्रात्मिकां तिथिं विहाय अप्रोप्रियंशो वर्तते वा तत्र व्यत्यस्यति वर्षारम्भः अन्यः विषयः अस्ति वर्तते वर्षारम्भः तथा च मासानां चान्द्रत्वं मासः व्यवहारे चान्द्रः एव भवन्ति यद्यपि गणनायां सौरमासानामपि गणना वर्तते किन्तु व्यवहारे प्रयोगे शुक्लप्रतिपदातः आरब्धः अमावास्यायां पूर्णः चान्द्रः मासः एव वेदेषु उपलभ्यते तस्यैव प्रयोगः भवति इति तथा च शुक्लादिकः कृष्णान्तः मासः वैदिकः तत्र वेदेषु तथैव लभ्यते न तु कृष्णादिकः मासः इति नेपालदेशेपि लोके व्यवहारे कृष्णपक्षान्तः एव मासः गृह्यते अथवा यथा अन्यत्र उत्तरभारते पूर्णिमान्तौ मासौ गृह्यते एतत् अतीव महत्त्वपूर्णं वर्तते तत् नेपालस्य इतिहासे प्राचीनकालः लिच्छविकालः इति कथ्यते तस्मिन् काले अविलिखितः शिलालेखाः बहवः लभ्यन्ते तेषु शिलालेखेषु अपि अमावास्यान्तः
प्रशान्तो मासः एव लभ्यते तथा च मल्लकाले मध्यकाले अपि अमावास्यान्तः मासः एव लभ्यते आधुनिके काले अपि काष्ठमण्डपोपत्यकायाम् अमावास्यान्तः मासः एव लोके अपि अस्तु किन्तु अन्यत्र पर्वतेषु अन्यत्र पर्वतेषु पूर्णिमान्तः मासः प्रचलति तत्रत्य या प्राचीना परम्परा अमावास्यान्तमासस्यैव वर्तते सद्यः क्रमशः भवत्सिद्धान्तानां प्रमाणानि स्थूलरूपेण परिशीलयामः तत्र प्रथमम् अधिकमासगणः सिद्धान्तस्य अंशः अधिकमासगणनायां भवन्मतानुसारेण गणनायाः कानि सौष्ठवस्य कानि प्रमाणानि विद्यन्ते तत्र इत्थं वर्तते यदा सौरमानेन उत्तरायणारम्भः भवति यस्मिन् दिने सङ्कुच्छाया दीर्घतमः भवति तस्मात् दिनात् प्रभृति उत्तरायणम् आरभ्यते वेदाङ्गज्योतिषे घर्मवृद्धिः इति उक्तं वर्तते घर्मवृद्धिः इति दिवसवृद्धिः दिनमानस्य वृद्धिः आरभ्यते यदा तदा उत्तरायणारम्भः यदा दिनमानस्य ह्रासः आरभ्यते तदा दक्षिणायणारम्भः इति एतत् सौरमानानुसारं कथनं तस्मिन्नेव दिने यदि शुक्लप्रतिपदा भवति तर्हि तत्र चान्द्रमानेन अपि उत्तरायणारम्भः तस्मिन् एव दिने भवति यदि एकस्मिन् वर्षे तथा भवति तर्हि अन्यस्मिन् वर्षे किं भवति चान्द्रवर्षस्य सूर्यवर्षात् एकादशदिनेभ्यः न्यूनता वर्तते तस्मात् एकादशदिनेभ्यः पूर्वमेव चान्द्रवर्षं समाप्यते शुक्लप्रतिपदा च आयाति तस्मिन् वर्षे अपि तस्याः शुक्लप्रतिपदायाः एव उत्तरायणारम्भः नववर्षारम्भश्च स्वीक्रियते इत्थम् एकस्मिन् वर्षे एकादश दिवस दिनानाम् अन्तरं भवति तर्हि सार्धद्वयोः वर्षयोः प्रायः एकस्य मासस्य अन्तरं भवति तदा अधिकमासः मन्तव्यः स च उत्तरायणस्य अन्ते वा दक्षिणायनस्य अन्ते भवति तस्य निर्धारणे बहवः विद्वांसः वेदाङ्गज्योतिषस्य व्याख्यातारः अपि यथार्थसिद्धान्तं ज्ञातुं न पारितवन्तः अस्माभिः बहु मयैव तत्र नेपालराष्ट्रियाभिलेखालये हस्तलिखितपुस्तकानाम् अध्ययनं कृत्वा एतस्य समाधानं प्राप्तं तत्र उल्लिखितमस्ति दशमीमभ्यतिक्रम्य यदा सङ्क्रमते रविः द्विराषाढसविज्ञेयः विष्णुः स्वपिति कर्कटे इति तेन एतदायतं यदा दक्षिणायनदिनं कृष्णपक्षदशमीतः अपि पश्चात् भवति दशमी एकादशी द्वादशी प्रभृतितिथिषु भवति तदा अधिकमासः द्वितीयाषाढः एवमेव उत्तरायणारम्भदिनं कृष्णपक्षस्य दशमीमेकादशी द्वादशी प्रभृतिषु दिनेषु भवति तर्हि तदा द्वितीयपौषमासः द्वितीयसहस्रमासः अधिकमासरूपेण भवति इति एषः सिद्धान्तः तत्र वर्णितः लब्धः तस्य आधारेण वयं वैदिकतिथिपत्रं कुत्र वर्णितः तत्र रत्नकरण्डिका ग्रन्थे द्रोणकृतरत्नकरण्डिका ग्रन्थे एषः श्लोकः वर्तते अस्तु तस्य उपलम्बेन अस्माभिः निश्चितरूपेण एषा पद्धतिः प्रवर्तयितुम् एवञ्च एषा पद्धतिः प्रयुज्यमाना वर्तते इत्यपि प्रमाणं वर्तते खलु तत्र लिच्छविकाले मल्लकाले च सहस्रवर्षपर्यन्तम् एषैव पद्धति नेपालदेशे आषाढं पौषमासञ्च विहाय अन्येषु मासेषु तत्र अधिकमासः
नैव उल्लिखितः केवलं तत्रैव उल्लिखितः लभ्यन्ते एवं तर्हि द्वितीयं भवत् सिद्धान्ते अहोरात्रात्मिका तिथिः खलु तस्मिन् विषये के कानि प्रमाणानि मुख्यं प्रमाणं तु वेदे एव लभ्यते अहोरात्रेभ्यः स्वाहा अर्धमासेभ्यः स्वाहा मासेभ्यः स्वाहा इति अहोरात्रैः अर्धमासः भवति अर्धमासाभ्यां मासः भवति मासाभ्यां ऋतुः भवति त्रिभिः ऋतुभिः अयनं भवति द्वाभ्याम् अयनाभ्यां वर्षं भवति इति वेदे एव संहिता तैत्तिरीयसंहितायां मध्यन्दिनीयवायसनेयी शुक्लयजुर्वेदसंहितायां च आगतं वर्तते तदनुसारम् अहोरात्रात्मिकः तिथिः इति सिद्ध्यति वैदिकीव्यवस्था सा तथा च वेदाङ्गज्योतिषे अपि द्विहेयं पर्वचत्वादि पादस्त्रिंशत्तु शैपिका इति वर्तते तथा च प्रथमं सप्तमं चाहुः रयणाद्यं त्रयोदशम् चतुर्थं दशमं चैव दुर्युग्मं बहुलेप्यतो इत्यत्रापि प्रथमम् इति प्रथमम् अहोरात्रम् एवमेव प्रयोगः अन्येषु महाभारतादिषु अपि अह इत्येव उच्यते तत्र पक्षान्तर्गतत्वेन अन्नः एव उल्लेखः लभ्यते तेन कारणेन प्राचीनकाले अहोरात्रात्मिका तिथिः एव प्रचलिता आसीत् इति ज्ञायते तस्यैव श्रौतस्मात् धर्मकर्मणि प्रयोगः कर्तव्यः इति तत्र सिद्धान्तरूपेण स्थापितं वर्तते एवञ्च भवतोक्तम् अस्य प्रयोगो अधुनापि दृश्यते क्वचित् इति एवम् एवं तत्र वयं यदा यदा धर्मकार्यादिकं कुर्मः तदा दिनस्य प्रथमे भागे कर्तव्यम् इति शास्त्रेण नियमः कृतः पूर्वाह्णे अथवा प्रातःकाले देवकार्यं कर्तव्यं विशेषतः क्षयतिथिश्राद्धं मध्याह्ने कर्तव्यं तथा पार्वणश्राद्धम् अपराह्णे कर्तव्यम् इति व्यवस्था वर्तते सा च व्यवस्था अहोरात्रात्मिकां तिथिमेव बोधयन्ति दिनस्य अन्न एव महत्त्वं बोधयति यदि तत्र गणितं क्रियते तदा अत्र समस्या भवति कस्मिंश्चित् दिने श्राद्धमेव न भवति इति आधुनिकः गणितज्ञः ज्योतिषिकः वदन्ति यतस्मिन् दिने न श्राद्धं भवति तदा तत्तु न साधु इति ये यः कोऽपि जनः ज्ञातुं शक्नोति तस्मिन् दिने कश्चन म्रियते तदा तु तस्य श्राद्धं भवति परं तस्मिन् दिने अद्य कोऽपि श्राद्धो न भवति तादृशं नास्ति वैदिक्यां परम्परायां सूर्यस्य उदयात् एव तिथिः प्रारभ्यते तत्र गणितस्य आवश्यकता केवलं पर्वकालज्ञानार्थं कर्तुं शक्यते तेन कदा अमावास्या इति निर्णेतुम् आवश्यकं भवति वैदिकानां कृते तर्हि आवश्यकं परम्परायामपि तस्य अत्र यद् सौरदिनस्य उल्लेखः वर्तते अधुना एतस्मिन् दिने एतत् कृतम् इति पुरातनग्रन्थेषु सुदि वदि इति अव्ययौ स्तः शुक्लदिनं बहुलदिनम् इति तस्य अर्थः सुदि सप्त सुबदि सप्त इति तिथयः एव तत्र दिनरूपेण प्रयुज्यन्ते स्म तत्र सौरदिनानि बहुशः न युज्यन्ते स्म तदपि प्रमाणमत् अस्यापेक्षया लोके स्फुटतिथिः इति प्रयुज्यते एवम् एवं स्फुटतिथिः इति उच्यते अत्र स्फुटतिथेः प्रेक्षकाणां स्पष्टतायै कृपया स्फुटतिथेः वर्णनं कुर्वन्ति वा भवन्तः स्फुटतिथिः नाम का स्फुटतिथिः इति यदा सूर्यस्य पृथ्वीतः विलोकने सूर्यस्य चन्द्रस्य च अन्तरं यदा द्वादशांशात्मकं भवति अत्र
द्वादशांशात्मकं भवति तादृशस्य अन्तरस्य अवधि एव तिथिः इति कथ्यते स्फुटतिथि तत्र चतुर्विंशतेः अंशानां यदा अन्तरं भवति तदा द्वितीया तिथिः इति समाप्यते इति अत्र व्यवस्था वर्तते तेन किं भवति तत्र दिवसस्य कस्मिन् भागे तादृशी स्थितिः भवति तादृशम् अन्तरं प्राप्तं भवति इति वक्तुं न शक्यते दिवसस्य पुनः गणना करणीयं यस्मिन् कस्मिन् अपि भागे भवितुं शक्नोति तर्हि तस्यां तिथौ निर्धारितानि धर्मकार्याणि कस्मिन् दिने कर्तव्यानि पूर्वस्मिन् वा अपरस्मिन् वा इति तत्र सन्देहः भवति तेन कारणेन तस्य प्रयोगः कठिनः अपि अस्ति तथा च व्यवहारे धर्मकार्याणां निश्चितकाल कालप्राप्त्यर्थं किञ्चित् कठिनता तत्र भवति अहोरात्रात्मकतिथिपक्षे तु तिथयः क्रमशः आगच्छन्ति ततः तत्तत्तिथिकार्याणि तस्मिन् तस्मिन् दिने क्रमशः कर्तुं शक्यन्ते अनुष्ठानस्य प्राधान्यात् तदेव उचितम् इति मन्यते एवञ्च चतुर्दश्याः अहोरात्रात्मिका तिथिः गृहीता चेत् चतुर्दश्याः अथवा पञ्चदश्याः वा लोपः भवति खलु कृष्णपक्षस्य तत् कथा कदा कथं भवति तत्र चान्द्रमासस्य अवधिः सार्धानि ऊनत्रिंशत् दिनानि मध्यममानेन भवन्ति द्वयोः मासयोः केवलम् ऊनषष्टिः दिनानि भवन्ति चान्द्रयोः द्वयोः मासयोः षष्ठिः दिनानि न भवन्ति यदि षष्ठिः अवविष्यन्ति तर्हि तु समस्या न कुत्रापि क्षयः न अवविष्यति तत्र ऊनषष्ठिः भवन्ति अतः द्वयोः मासयोः एकं दिनं न्यूनं भवति तस्य स्थापनं कृष्णपक्षस्य चतुर्दश्यां क्रियते इति अवगम्यते अतः तथा पञ्चाङ्गनिर्माणावसरे तिथिपत्रनिर्माणावसरे तथैव तिथीनां गणना कार्यम् एवञ्च कश्चन उत्सवः चतुर्दश्याम् आचरणीयश्चेत् तस्य लोपो भवति चेत् तदा किं कार्यं तस्य अपि नियमः भवति चतुर् अमावास्यायाः पुरस्तात् चतुर्दशी भवति चतुर्दश्याः उत्सवं कृत्वा अमावास्यायाः कर्मकर्तव्यम् तत्र अन्यः उत्सवः अस्ति तर्हि तस्य अनुष्ठानं कर्तव्यम् इति नियमेन तत्र एषः नियमः प्रचलति यत् चतुर्दश्याः कर्म अमावास्यायाः पूर्वदिने कार्यं एवञ्च अहोरात्रात्मिकतिथिः गृह्यते चेत् केषुचित् मासेषु नवविंशतिः दिनानि भवन्ति केषुचित् त्रिंशत् दिनानि किञ्च पर्वकालनिर्णये उभयत्रापि समानमेव खलु पर्व यथा पार्वणकर्म नाम स्थालिपाकः अपि च पौर्णमासेष्टिः दशेष्टिः तद् पर्वक्षणम् आधारीकृत्य निश्चिन्वन्ति कदा करणीयति तदुभयपक्षे अपि समानमेव तत्र अमावास्या पर्वणः निर्धारणं अमावास्या कृत्यस्य निर्धारणं च उभयपक्षे समानम् इव भवति लक्ष्यते एवञ्च भिन्नता भवितुमर्हति कदाचित् तु भिन्नता भवितुमर्हति तत् कथं तत्र तेषां तिथिनिर्णयस्य पद्धतिः सायङ्काले या तिथिः अस्ति बहुशः शिवरात्रि त्रयोदश्या रात्रौ एव भवति यदि तत्र पञ्चाङ्गपत्रकं दृश्यते तर्हि कारणं यत्
त्रयोदशी दिनपर्यन्तम् अस्ति अथवा सायङ्कालपर्यन्तं गणितीया त्रयोदशी अस्ति तदा तस्मिन् दिने चतुर्दशी भवितुम् अर्हति. परं चन्द्रः यदि तत्र चन्द्रस्य गतिः एतादृशी न भवितुं शक्नोति यत् तत्र न लुप्येत चतुर्दशी, तथापि भवितुं शक्नोति. एवञ्च युष्माकं सिद्धान्ते तृतीयांशः वत्सरस्य आरम्भः एवम् उत्तरायणं निकटस्थ शुक्लप्रतिपदातः. अस्य विषये तस्मात् पूर्वम् अस्मिन्नेव इतोपि एकं प्रमाणं भवद्भ्याम् उक्तम्. अधुनापि चतुर्दश्याः लोपः कुत्रचित् व्यवहारे दृश्यते इति, कृपया तद्विषये वदतु. एवं तत्र अस्माभिः तत्र बर्मीयानां पञ्चाङ्गपत्रकं तु न दृष्टं, न प्राप्ति. परं तत्र बर्मादेशात् आगतः कश्चन संस्कृतविद्यार्थी आसीत् बहुकालं पूर्वम्. तेनोक्तं यत् एतत् ज्ञात्वा यद् यत् एषः सिद्धान्तः अस्ति इति, ओहो यत् एष एव सिद्धान्तः तत्र बर्मीयानां तत्र हिन्दूनां वैदिकानां च व्यवहारे प्रसरन् अस्ति, तत्र चतुर्दशी एव लुप्यति इति. तत्र बर्मादेशीयाः तथा कुर्वन्ति अधुना अपि इति, तदपि व्यवहारतः प्रमाणं लब्धम्. न केवलं हिन्दुकाः अपि च अपि तु बौद्धः एवम् एवं बौद्धः अपि ते चान्द्रमानमेव अनुसरन्ति सर्वे, अपि च बौद्धः एवम् एवं तथा एव क्रियते. तत् व्यावहारिकं प्रमाणं शास्त्रे दृष्टं, तद् व्यवहारेपि दृष्टम्. एवञ्च वत्सरारम्भस्य विषये भवत् सिद्धान्तस्य पक्षे कानि प्रमाणानि? तत्र वेदाङ्गज्योतिषे माघशुक्लप्रपन्नस्य पौषग्रहणसमापिनः युगस्य पञ्चवर्षस्य कालज्ञानं प्रचक्षते इति उक्तं वर्तते. माघः इति उत्तरायणस्य प्रथमो मासः. तत्र तस्यैव तपः इत्यपि नाम, तपस्तपस्यौ शिशिरः. ततः एव वर्षारम्भः वेदाङ्गज्योतिषे अस्ति. तथा च उत्तरायणं देवानां दिनं, दक्षिणायनं रात्रिः इत्यपि लभ्यते, पुराणेषु अपि लभ्यते. तेन कारणेन दिनादेव वर्षारम्भः भवेत् इति वचनानि अपि लभ्यन्ते. तेन कारणेन उत्तरायणतः एव वर्षारम्भः इति अस्माभिः स्वीकृतम् अस्तु. पुराणेषु अपि एषः विषयः आगच्छति. पञ्चानामपि पञ्चानामपि वर्षाणाम् अद्य संवत्सरस्मृता, ऋतूनां शिशिरश्चापि मासानां माघ एव च इति वायुपुराणादिषु विविधेषु पुराणेषु एष आगच्छति इति. प्रथम ऋतुत्वेन शिशिरस्य, प्रथममासत्वेन माघमासस्य उल्लेखः. एवं व्यत्यासेन कालगणनया अस्माकं कर्मसु के प्रभावः भवन्ति इति कृपया भवान्. तत्र यदा अस्माकं जीवनं ऋतुबद्धं वर्तते, विशेषतः वयं पर्वतीयः सर्वान् अपि ऋतून् अनुभवामः, तेन कारणेन अस्माकं व्यवहारे, जीवने, वस्त्रधारणे, अस्माकं दैनिकभोजनप्रयोगे च ऋतूनां प्रभावः अस्ति. कदा कृषिकार्यं, कदा धान्यरोपणं कर्तव्यं, कदा धान्यकर्तनं कर्तव्यम् इत्यादीनि सर्वाणि कार्याणि ऋतुसम्बद्धानि. तथैव वैदिकैः ऋतुबद्धानि कार्याणि क्रियन्ते इति. तत्र उपाकर्मस्य यत्र कुत्रापि गृह्यसूत्रेषु उपाकर्मकालः प्रोक्तः, तदा तत्र न केवलं मासस्य नाम, परं तत्र ओषधीनां प्रादुर्भावे इति ऋतुलक्षणमपि उच्यते. तेन कारणेन नक्षत्रस्य मुख्यत्वं नास्ति, ऋतूनां मुख्यत्वम् इत्यत्र बहूनि प्रमाणानि लभ्यन्ते. तेन कारणेन यदि वयं नक्षत्रगणनामेव अनुसरामः तदा ऋतुः
नश्यति। यदा ग्रीष्म प्रारभते तदा वसन्त इति वसन्तस्य कार्यं कुर्मः, तदा यदा वर्षा भवति तदा क्षेत्ररोपणं तु कुर्मः, तद् व्यवहारतः ज्ञायते। परं शास्त्रीयं कर्म तु यत् नक्षत्रवर्धमास एव साधु इति मन्यामहे तर्हि तस्य ऋतोसमयः गच्छति इति कारणेन तस्य हानिः भवति इति ज्ञातुं शक्यते। तर्हि अस्माकं मासगणना एव आर्थवी स्यात् इति सिद्धम् एव अस्माकं प्रयोगसौष्ठवार्थम् एव एवमेव अहोरात्रात्मिका तिथिः अस्माकं प्रयोगे कं व्यत्यासं तत्र अधुनापि बहुधा श्रूयते अद्य रामनवमी अथवा श्वः रामनवमी इति विवादः पौनःपुन्येन श्रूयते। तिथिनिर्णयस्य बहुशः लिखितमपि मध्यकालीयैः बहुशः तिथिनिर्णयविषये लिखितं, परं विवादः प्रचलति। तस्यापि कारणम् एतदेव यद् दिनस्य महत्त्वं यस्य कस्यापि कृत्यस्य दिनस्य कथमे भागे कर्तव्यम् इति अस्माकं पूर्वजानां दृष्टिः या आसीत् तदुपेक्षया तिथिगणितात्मकतिथेः प्राधान्यम् इति अत्र कारणम् इति मन्यामः। तत् क्रमशः न भवति, तत्र यदि अहोरात्रात्मकतिथिः न स्वीक्रियते तर्हि तिथि तत्र पर्वणाम् अनुष्ठानं क्रमशः न भवति, तत्र मध्ये त्रुटिः वा भवति अथवा अधिकानि दिनानि पर्यन्तं तिथीनां स्थितिर्भवति तर्हि मध्ये एकं दिनं रिक्तं भवति। एतेन कारणेन क्रमशः यानि पर्वाणि आयोजनीयानि भवन्ति अनुष्ठेयानि भवन्ति तेषाम् अनुष्ठानं क्रमशः न भवति। उदाहरणं तु नवरात्रस्यैव गृहीतुं शक्यते, नवरात्रम् इति नवरात्रात्मकं पर्व, तत् कदाचित् गणितीयतिथेः कारणात् अष्टरात्रात्मकमपि भवितुमर्हति, परं तत्रापि विशेषतः काष्ठमण्डपनगरस्य परम्परा एषा वर्तते, सप्तमीतः आरभ्य नवमीपर्यन्तं विशेषमहत्त्वाधायिरूपेण गृह्यते। तत्र यदि तिथिः गणिते लुप्यते तदापि तत्र परम्परागता रूपेण ये आचरन्ति ते तं नैव मानयन्ति, सप्तमी अद्य सप्तमीकृत्यं, श्वः अष्टमीकृत्यं, परश्वः नवमीकृत्यं, ततः अन्यस्मिन् दिने विजयादशमी इति प्रकारेण तस्यापि परम्परा सुरक्षिता। तथैव लक्ष्मीपूजा यदा भवति अन्यस्मिन् मासे, तत्र शारदनवरात्रात् अन्यस्मिन् मासे लक्ष्मीपूजा भवति, दीपमालिका भवति, तत्रापि विशेषतः चतुर्दशी कृत्यं, तत्र अमावास्या कृत्यं, तथा गोवर्धनपूजा प्रतिपदकृत्यं, तत् कदापि तैः एकस्मिन् त्रिभ्यः दिनेभ्यः एव क्रियते, सा परम्परा अपि तत्र सुरक्षिता, तदपि प्रमाणम् अपरमपि भवता प्रमाणम् उक्तं यत् भास्कराचार्येण ब्रह्मगुप्तेन तिथि गणितविधिः आसीत् सः, तत्र गणितविधत्वेन तत्र द्वादशात्मकतिथे स्फुटतिथिरिति उच्यते ज्योतिषिके, तस्य प्रसारः ब्रह्मगुप्तेनापि कृतः, तत्पूर्वमपि प्रारब्धम् संहिताङ्गकाराय अस्मिन् संहिताङ्ग इति ज्योतिषवेदाङ्ग, ज्योतिषवेदाङ्गे स्फुटतिथिः नास्ति, तेन कारणेन तदसत् स्फुटतिथ्यज्ञानतस्तदसत् इति उक्त्वा संहितायां संहिताङ्गे वेदाङ्गे स्फुटतिथिज्ञानं नास्ति, तस्मात् तेषां तत्र चन्द्रस्य सूक्ष्मं गणितं नास्ति इति कृत्वा तद् असत् इति उक्तम् इत्यपि प्रमाणं यत् तत्र वैदिकानां मुख्यानां वैदिकानां ज्योतिषे तेषां प्रचलने अपि स्फुटतिथि नासीदिति। साधु, एतदपि बलवत् प्रमाणम् एवं तस्मिन् काले ब्रह्मगुप्तस्य काले आचरणे एतद् दृश्यत एव अहोरात्रात्मिका तिथिः इति। साधु, एवञ्च वत्सरारम्भस्य भवत्पक्षस्य ग्रहणे अस्माकं व्यवहारे को व्यत्यासो भवेत्? अस्माकं मुख्यः व्यत्यासस्तु
अत्र कः संवत्सरः प्रचलति इति तर्हि केवलं नाम्नि नाम अस्ति न केवलं नाम संवत्सर परिवत्सरादीनां तत्र संवत्सरे कस्य दानं बहु कर्तव्यं परिवत्सरे कस्य इति पुराणेष्वपि आगच्छति तत्र कर्म व्यत्यासोऽपि भवति परिवत्सर अथ आगामिन्याम् अमावास्यायाम् इदावत्सरस्य समाप्तिः मुख्यया वेदाङ्गज्योतिषपद्धत्या इति अस्माभिर्निर्णीतं तस्य अन्यस्मिन् दिने शुक्लप्रतिपदायाम् इदावत्सरस्य इति न वक्तव्यम् अथ परिवत्सरारम्भः तेन कारणेन च इद्वत्सरारम्भः तत्र वत्सराणां नाम परिवर्तनं भवति तदनुसारं तस्य संवत्सर पञ्चसंवत्सराणां नामानि तु वेदे एव सन्ति केचन यदुच्यते तत् पञ्चसंवत्सरात्मक वेदाङ्गज्योतिषं स्वल्पकालेभ्य एव तत्र अशुद्धगणितत्वात् निराकृतं भवेत् तत् न युक्तम् इति तत्र वैदिकैः त्यक्तं भवेत् इति के तत्र ज्योतिष इतिहासकारः प्रसिद्धः इतिहासकारः शङ्करबालकृष्णदीक्षितः अपि लिखति परं तेषां वैदिकज्ञानस्याभावात् तदुक्तम् इति वयं मन्यामहे तत्र प्रमाणमपि अस्ति यत् तत्र एतस्योपयोगस्तु तस्मिन् काले केवलं वेदाङ्गज्योतिषमेव आसीत् वैदिकसमयस्तु अधुनापि अन्वेषकैः तत्र पञ्चसहस्र वर्षपूर्वमिति तु सर्वथा निश्चितम् इति कृत्वा तस्मिन् दिशे तस्मिन् समये एतेनैव सर्वविधा गणना क्रियते स्म तत्र दृष्ट्वा क्रियते इति ब्राह्मणग्रन्थेषु उक्तमेव तद्गणितमेव तत्र वेदाङ्गज्योतिषग्रन्थे एव उक्तम् इत्युपायसमुद्देशो भूयोप्येनं प्रकल्पयति इति तत्र छायाया व्यवहारः वेदे एव वर्तते छायाया कथं ज्ञायते तत्र सूर्यस्य अवस्थितिः अयनम् इति अस्मात् परम्परा दिनमानस्य च छायाया च छायायाश्च प्रयोगं कृत्वा वैदिकः सर्वथा तत् कदा सूर्यः दक्षिणतः उत्तरं प्रति प्रारभते सर्वं ते शुद्धतया गणितं कुर्वन्ति स्म इति ज्ञायते तेनापि अत्र गणितस्य अशुद्धत्वं न सङ्गनीयं गणितस्य प्राथम्यं नास्ति वेदाङ्गज्योतिषे तत्तु उपायप्रदर्शनात्मकमेव इति यदि बुध्यते तदा सरलतया एतस्याः गणनायाः प्रयोगः कर्तुं शक्यः एवञ्च आर्य यदि अहोरात्रात्मिका तिथिः गृह्यते तिथिगणने तर्हि पूर्णिमा कदा इति विचिकित्सा भवति खलु तस्मिन् विषये भवान् किञ्चित् वदतु तत्र कतिषु दिनेषु अमावास्यायाः अनन्तरं कतिषु दिनेषु पूर्णिमा आगच्छति इत्यत्र विचारः कर्तुं शक्यते तत्र यदि पञ्चदशसु दिनेषु पूर्णिमा आगच्छति चन्द्रमः अपि पूर्णः भवति तदा तर्हि सा तु पञ्चदशी अपि भवति पूर्णिमा अपि भवति तस्मिन् दिने पूर्णिमाकृत्यं भवति यदि षोडशे दिवसे चन्द्रमः पूर्णः भवति इति चेत् पञ्चदशे दिवसे अनुमतिः पूर्णिमा इति वेदेषु एव उल्लिखितं वर्तते तत्र अमरकोश प्रसिद्धे नामलिङ्गानुशासनाख्ये अमरकोशनाम्ना प्रसिद्धे ग्रन्थे अपि अमावास्या त्वमावास्या दर्शसूर्येन्दुसङ्गम सा दृष्टेन्दुश्चिनीवाली सा नष्टेन्दुकुल कलाकुः एवमेव कलाहीने सानुमतिः पूणे राका निशाकरे इति कलाहीने अनुमतिः पूर्णिमा भवति पञ्चदशे दिवसे कला यदि पूर्ति कलाकूर्तिः न भवति तर्हि अपि अनुमतिः पूर्णिमा भवति अस्तु सिद्धान्त साधु एतत् जिज्ञासे भवत्पितृणैः
कथं नेमे इमे संशयः लब्धः अस्माकं अस्माभिः दृश्यमाना रूढा परम्परा कुत्रचित् भ्रष्टा इति कथं संशयो जातः? तत्र ते बाल्यकालादेव अतीव जिज्ञासवः अध्ययनशीलाः च आसन् इति ज्ञायते। तैः तत्र विश्वविद्यालये शास्त्रीकक्षायाम् अध्ययनस्य अवसरे संस्कृतवाङ्मयेतिहासग्रन्थे बलदेवोपाध्यायमहोदयस्य ग्रन्थः तत्र पठितः। तत्र वेदानां वेदाङ्गानां च षण्णामेव वेदाङ्गानां संक्षिप्तः परिचयः प्रदत्तः अस्ति। ततः प्रवृत्तेव तेषाम् एतादृशः विचारः उत्पन्नः। अस्माभिः वेदस्य अध्ययनं कार्यं, षण्णां वेदाङ्गानां च अध्ययनं कार्यमिति। तत्र ज्योतिषात् वेदाङ्गत्वेन लगदमुनिप्रोक्तस्य वेदाङ्गस्य परिचयः अपि दत्तः। ततः एव तैः साङ्गवेदाध्ययनस्य विचारं गृहीत्वा अग्रे गतः। तदनन्तरं पुनः निरुक्तस्य अध्ययने अपि वेदञ्च वेदाङ्गानि च मन्त्राणाम् अर्थज्ञानाय ब्राह्मणग्रन्थस्य वेदाङ्गानां च अध्ययनं कर्तव्यम् इति निरुक्तस्य वचनेन अपि ते प्रभाविताः। तथा च व्याकरणमहाभाष्यस्य ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदो ध्येयो ज्ञेयः इति वचनेन अपि ते प्रभाविताः। तथा क्रमशः प्रातिशाख्यशिक्षाणां कल्पसूत्राणां पाणिनीयव्याकरणस्य सवार्तिकस्य सभाष्यस्य निरुक्तस्य पिङ्गलच्छन्दसूत्रस्य लगदमुनिप्रोक्तस्य वेदाङ्गज्योतिषस्य च अध्ययने ते संलग्नः। ततः प्रचलने तत्र शास्त्रे च यः भिन्नतः दृष्टः तेषां तासां विषये अधिकं चिन्तनं तैः कृतं। तदनन्तरम् एकः निष्कर्षः आनीतः। तर्हि साङ्गस्य वेद साङ्गानां वेदानाम् अध्ययने तेषां प्रवृत्तिर्जाता। एतदवश्यं ब्राह्मणेन निष्कारणं कार्यम् इति। तदनन्तरं विशिष्य ज्योतिर्वेदाङ्ग अध्ययनेन संशयं लब्धवान् अस्माकं रूढपरम्परा ततः विचलिता तेन इतोपि जिज्ञासया प्रमाणानि अवलोकितानि अन्यत् सिद्धान्तम् आविष्कृतम् पुनरुद्धृतम् इत्थं च कृतं यत् पूर्वमेव ज्ञातं तै मूलं वेदाङ्गज्योतिषं तु लगदमुनिप्रोक्तं वर्तते इति। अतः तैः अन्ये ग्रन्थाः सिद्धान्तज्योतिषग्रन्थाः न अधीताः, तेषां परिशीलनं न कृतं। यतोहि तेषाम् अध्ययने कृते एतस्य अर्थज्ञाने अपि अवरोधः भवेत्, एका पूर्वतना भवेत् इति धिया पूर्वं तेषाम् अध्ययनम् अकृत्वा एतस्यैव पूर्वं कार्यम् इति। तैः एतेषां वेदाङ्गज्योतिषस्य बहुविधव्याख्यानानां सङ्ग्रहः तैः कृतः। सुधाकर सोमाकरभाष्य सुधाकरव्याख्यासहितस्य ग्रन्थस्य तैः अनुशीलनं कृतं। तथा च श्यामशास्त्री महोदय रचितायाः व्याख्यायाः अपि ग्रन्थस्य अपि सङ्ग्रहः तैः कृतः। अन्यस्मै अपि अध्येतु कामाय जनाय अपि तत् पुस्तकमपि दत्तम्। अनेन प्रकारेण तैः एतस्मिन् स वेदाङ्गस्य महत्त्वं ज्ञात्वा एतस्य अध्ययनं कृत्वा तत्र लोकप्रचलनस्य भिन्नताम् आकलय्य श्रौते कर्मणि स्मार्ते कर्मणि च वेदाङ्गज्योतिषस्य प्रयोगः अनिवार्यः इति निष्कर्षः स्थापितः। साधु साधु। एवञ्च भवतां सिद्धान्तस्य प्रस्तुतिः अधुना जैनविश्वविद्यालये भवद्भ्यां कृता। तत्र आहिताग्नयः साम्प्रदायिकाः आसन् इति श्रुतं, तेषाम् अपि च भवद्भ्यां मत्तूरु ग्रामो गतः यत्र वर्तन्ते नैके वैदिकाः अग्निहोत्रिणश्च, तेषां प्रतिक्रिया कीदृशी आसीत्? एषा
वार्ता अपि महत्वपूर्णा वर्तते. ते देशां एतादृशस्थितिः यत् एषः ग्रन्थः एव अस्माकं गुरुपरम्परागतः इत्यत्र सर्वेषाम् ऐकमत्यम्. पञ्चसंवत्सरमयं युगाध्यक्षं प्रजापतिं दिनद्वयनमासाङ्गं प्रणम्य शिरसा शुचिः ज्योतिषामयनं पुण्यं प्रवक्ष्यम्यनुपूर्वस सम्मतं ब्रह्मणेन्द्राणं यज्ञकालार्थसिद्धये इति आरब्धः ज्योतिषग्रन्थः एव अस्माकं गुरुपरम्परागतः इति सर्वे वैदिकाः जानन्ति, स्वीकुर्वन् स्वीकुर्वते तथा च तत्रापि तैः तथैव उक्तम्. अस्माभिः एतत् स्थापितं यत् वेदाङ्गज्योतिषस्य मुख्यः ग्रन्थः लघुलघुमुनिप्रोक्तः एव. अन्ये यदि ग्रन्थाः भवेयुः सिद्धान्तज्योतिषकालात् प्राक्तनः, यदि अन्ये ग्रन्थाः अपि लब्धाः इति तत्र चर्चा जाता, ते ग्रन्थाः एतस्य परिशिष्टरूपः पूरकः वा भवेयुः इति अस्माभिः तत्र उक्तं, तैः अनुमोदितं. तत् प्रायः अहं मन्ये तैः तत् स्वीकृतमेव अनौपचारिकरूपेण स्वीकृतमेव. तथा च ये वेदविद्यालयं सञ्चालयन्ति तैः अपि तत्र मुत्तुरग्रामस्थैः वैदिकैः अपि एतदेव उक्तं यत् यदि लघुलघुमुनिप्रोक्तस्य वेदाङ्गज्योतिषस्य व्याख्यानं लभ्यते तर्हि वयं तस्य अध्ययनं चालयामः इति उक्तम्. एवञ्च लोके भ्रमो वर्तते उत्तरायणस्य आरम्भः कदा, मकरसङ्क्रमणकाले वा अथवा छायां दृष्ट्वा निर्णेतव्यं वा इति. तत्र भवद्विचारः कः, अपि च तस्य लोके रूढिः वर्तते वा इति जिज्ञासे. तत्र छायया एतस्य निर्णयः येन केन अपि जनेन कर्तुं शक्यते. तथा वयम् एकम् अत्र शङ्कुं स्थापयामः, तर्हि किं भवति, तस्य शङ्कुः छाया यत्र कुत्र अपि भवितुं शक्नोति. यदि अत्र भवेत् छाया, अत्र पतिता भवेत्, सूर्यः अत्र भवेत् मध्याह्ने, अस्तु कस्मिंश्चन दिने मध्याह्ने सूर्यस्य छाया अत्र भवति, तर्हि तदनन्तरं यद्दिनं तत्र सूर्यस्य छाया यदि अत्र गच्छति एषा उत्तरादिक्, एषा तु दक्षिणादि, तत्र यदि द्वितीयदिने छाया इतः गच्छति तर्हि तद् उत्तरायणं, द्वितीयदिने छाया अत्र गच्छति अग्रे गच्छति तर्हि तद् दक्षिणायणं, सूर्य दक्षिणतः गच्छति, छाया उत्तरतः गच्छति इति द्वाभ्यां दिनाभ्यामेव ज्ञातुं शक्यते स्वतः एव. कस्यापि यन्त्रस्य वा अथवा पञ्चाङ्गपत्रस्य आधारेण प्रत्यक्षरूपेण अयनं किं प्रचलति इति ज्ञातुं शक्यते. तेनैव क्रमेण यदि बहुषु दिनेषु वयं पश्यामस्तर्हि यदा छाया सर्वतः दीर्घा भवति, दीर्घतमा भवति, तद्दिनम् उत्तरायणदिनम्. तदैव गगनारम्भः भवति इति मन्ये. तदनन्तरं छाया पुनः रसीयसि भवितुं लग्नः भवति. एवम् उत्तरायणदिनं यदा ज्ञायते तदनन्तरं यदि चन्द्रं पश्यामः तर्हि तस्मिन् दिने कः तिथिः भवेत् इति ज्ञातुं तत्र अनुमातुं वयं शक्नुमः. तिथि यदि कृष्णपक्षस्य नवमीतः पश्चात्तनी भवेत् तर्हि तदनन्तरायां प्रतिपदि वत्सरारम्भः. यदि तिथि दशमीतः प्राक्तनी
भवति तर्हि ततः पूर्वतन्यमेव प्रतिपदायां वत्सरारम्भः उदगायनारम्भः शिशिरारम्भः तपोमासारम्भश्च भवति इति सिद्धान्तः।